यै सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः स्वजनहार्दम् च हार्दितेष्वेवमे मनः किमे तन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणम् चित्तम् विगुणेष्वपि बन्धुषु तेषाम् कृते मे निःश्वासो दौर्मनस्यम् च जायते करोमि कीयन्नमनस्तेष्वप्रीतिह्वनिष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतम् मुनिम् समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तुतौ यथा न्यायै यथार्हन्ते न संविदम् उपविष्टौ कथा काश्चिच्चक्रतुर्वैश्यपार्थिवौ राजोवाच भगवंस्त्वामहम् प्रष्टुमिच्छाम्येकम् वदस्व तत् दुःखाय जन्मे मनसः स्वचित्ता यत्तताम् विना मम त्वम् राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमे मुनि सत्तम ममत्वं गत राज्यस्य राज्याङ्गे खखिलः पि इल्ली अवग्रहदन कमलसबेको जानतो पियथाज्ञस्य किमे मुनि सत्तम अयम् च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः जि के ज्यावत्तु महाप्रणकुट्टिते तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति